कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते अष्टमस्कन्धे अथ दशमोऽध्यायः। श्रीशुक उवाच इति दानवदैतेया नाविन्दन्नमृतं नृप युक्ता कर्मणि यत्ताश्च वासुदेवपराङ्मुखाः साधयित्वामृतं राजन् पाययित्वा स्वकान्सुरान् पश्यतां सर्वभूतानां ययौ गरुडवाहनः सपत्नानां परामृद्धिं दृष्ट्वा ते दितिनन्दनाः अमृष्यमाणा उत्पेतुर्देवान् प्रत्युद्यतायुधाः ततः सुरगणाः सर्वे क्षुधया पीतयैधिताः प्रतिसंयुयुधुः शस्त्रैर्नारायणपदाश्रयाः तत्र दैवासुरो नाम रणपरमदारुणः रोध्यश्युदन्वतो राजंस्तुमुलो रोमहर्षणः तत्रान्योन्यं सपत्न्यास्ते संरब्धमनसोरणे समासाध्यासभिर्वाणैर्निर्जग्नुर्विविधायुधैः शङ्कतूर्यमृदङ्गाणां भेरीडमरणामहान् हत्यस्वरथपत्तीनां नदतां निःश्वनोऽभवत् रथिनो रथविस्तत्र पत्तिभिः सह पत्तयः हयाहयैर्भाष्यैभिः समसज्जन्त संयुगे उष्ट्रैः केचिदिभैः केचित् अपरे युयुधुः खरैः केचित् गौरमृगैरिक्षैर्द्विभिर्हरभिर्भटाः गदैकङ्कैर्वकैरन्ये शेनभाषैर्तिमिङ्गलैः सरभिर्महिषैः खड्गैः गौरशैर्गवयारुणैः शिवाभिराखुभिः केचित् क्रकलाशैः शशैर्नरैः वस्तिरेके कृष्णसारैर्हंसैरन्ये च शूकरैः अन्ये जलस्थलखगैः षट्वैर्विकृतविग्रहैः सेनयोरुभयोराजन् विवसुस्तेऽग्रतोऽग्रतः चित्रध्वजपटैराजन् नाथपत्रैः महाधने वज्रदण्डैर्यजने वाहचामरैः वातोद्धूतोत्तरोष्णीश्चैर् अर्चिभिर्वर्मभूषणैः स्फुरद्भिर्विशदैः शस्त्रैः श्रुतरां सूर्यरश्मिभिः देवदानववीराणां ध्वजिन्यौ पाण्डुनन्दन रेजतुर्वीरमालाभिर्यादशामिव सागरौ वैरोचनो बलिः शङ्खे सोऽसुराणां च मूपतिः यानं वेहायशं नाम कामगमयनिर्मितं सर्वसङ्ग्रामकोपेतं सर्वाश्चर्यमयं प्रभो अप्रत्यर्कमनिर्देश्यं दृश्यमानमदर्शनम् आस्तिस्तद्विमानाग्र्यं सर्वानीकाधिपैर्वृतः बालव्यजनछत्राग्र्यै रेजे चन्द्र इवोदये तस्यां संसर्वतो यानेर्यूथानां पतयोऽसुराः नमुचि शम्बरो बाणो विप्रचित्तिरयोमुखः द्विमूर्धा कालनाभूत प्रेहेतिर्हेतिरिल्बलः शकुनिर्भूतसन्तापो वज्रदंष्टो विरोचनः हयग्रीवशङ्कुशराः कपिलो मेघदुन्दुभिः तारकश्चक्रदक्षुम्भो निशुम्भो जम्भ उत्कलः अरिष्टोरिष्टनेमिश्च मयश्च त्रिपुराधिपः अन्ये पौलोमकालेया निवातकवचादयः अलब्धभागा सोमश्च केवलं क्लेशभागिनः सर्व एते रणमुखे बहुशो निर्जतामराः सिंहनादान् विमुञ्चन्तः शङ्खादद्भुर्महारवान् दृष्ट्वा सपत्नानुत्सिक्तान् वलभित्कुपितो भृशम् ऐरावतं दिक्कर्णम् आरूढ शुशुभेश्वरात् यथास्रवत्प्रशवणम् उदयाद्रिमहर्पतिः तस्यासन् सर्वतो देवा नानावाहध्वजायुधाः लोकपाला सहगणैर्वाव्यग्निर्वरुणादयः चैन्योन्यम् अभिसंश्रित्य
क्षिपन्तो मर्मभिर्मिथः आह्वयन्तो विशन्तोऽग्रे युयुधुर्द्वन्द्वयोधिनः युयोधबलिरन्ध्रेण तारकेण गुहोष्यत वरुणो हेतनायुध्यन् मित्रो राजन् प्रहेतिना यमस्तु कालनाभेन विश्वकर्मा मयेन वै शम्बरो युधे त्वष्ट्रा सवित्रा तु विरोचनः अपराजितेन नमुचिर अश्विनो वृषपर्वणा सूर्यो बलिश्रुतेर्देवो वाणिज्येष्टैः सतेन च राहुणा च तथा सोमः पुलोम्ना युयुधे निलः निशुम्भ शुम्भयोर्देवी भद्रकाली तरस्विनी वृषाकपिस्तुजम्भेन महिषेण विवावशुः इल्वलः सहवातापिर्ब्रह्मपुत्रैररिन्दम कामदेवेन दुर्मर्ष उत्कलो मात्रभीषः बृहस्पतिश्चोषनशा नरकेण शनैश्चरः मरुतो निवातकवचैः कालयैर्वशवो मराः विश्वे देवास्तु पौलोमयि रुद्राक्रोधवशैषः त एव माजावशुरासुरेन्द्रा द्वन्द्वेन संहत्य च योद्यमानाः अन्योन्यमासाद्य निजग्नुरोजसा जिगीषवस्तीक्षषणासितोमरैः कुशुण्डविश्चक्रगदृष्टिपट्टिशैः शक्त्युल्मुखैः प्रासपरश्वधैरपि निशंस्रभल्लैः परिघैः समुद्गरैः शविन्दपालैश्च शिरांसि चिच्छदुः गजास्तुरङ्गासरथा पदातयः सारोहवाः विविधा विखण्डिताः निकृष्टबाहुरुशिरोधराङ्ग्र्य छिन्नध्वजे स्वासतनोत्रभूषणाः तेषां पदाघातरथाङ्गचूर्णिता दायोधनादुल्वण उत्थितस्तदा रेणुर्दिशखं द्युमणिं च छादयन् न्यवर्तताशक्स्तुतिभिः परिप्लुतात् शिरोभिरुदद्धूतकिरीटकुण्डलैः संरम्भदृग्भिः परिदष्टदच्छदैः महाभुजैः साभरणैः सहायुधैः सा प्रसृता भूकरभोरुविर्बभौ कबन्धास्तत्र चोत्पेतुः पतितस्वशिरोक्षिभिः उद्यतायुधदौर्दण्डैराधावन्तो भटान्मृधैः बलिमहेन्द्रदशभिस्रभिरैरावतं चतुर्भिश्चतुरो वाहान् एकनारोहमार्च्छयत् सौतानापततशक्रस्तावद्भिः शीघ्रविक्रमः चिच्छेदनिशितैर्भल्लैरसम्प्राप्ताः सन्निव तस्य कर्मोत्तमं वीक्ष्य दुर्मर्षशक्तिमाददे तां ज्वलन्तीं महोल्काभां हस्तस्तामस्य नरहरिः ततः शूलं ततः प्राशं ततस्तोमरमृष्टयः यज्ञशस्त्रं समादध्यात् सर्वं तस्य नदविभुः ससर्जाथाशुरीं मायाम् अन्तर्धानगतोऽसुरः ततः प्रादुर्भूशैलः सुरानीकोपरि प्रभो ततो निपेतुस्तरवो दह्यमानादवाग्निना शिलासटङ्कशिखराश्चूर्णयन्त्योद्विषद्बलं महोरगाशमुत्पेतुर्दन्तशूकासवृश्चिकाः सिंहव्याघ्रवराहाश्च मर्दयन्तो महागजान् यातु धान्यस्य शतशः शूलहस्ता विवाससः छिन्दिविन्धीतिवादिन्यस्तथा रक्षो गणा प्रभो ततो महाघना व्योम्नि गम्भीरपरुषश्वनाः अङ्गारान्मुमुचुर्वातैराहतास्तनयित्नवः सृष्टो दैत्येन सुमहान् वह्निश्वसनसारथिः सांवर्तक इवात्युग्रो विबुधध्वजनीमधाक् ततः समुद्र उद्वेलः सर्वतः प्रत्यदृश्यत प्रचण्डवातैरद्धूत तरङ्गावर्तभीषणः एवं दैत्यैर्महामायैर् अलक्ष्य गतिभीषणैः सज्जमानासु मायासु विषेदुषुरसैनिकाः न तत्प्रतिविधिं यत्र विदुरिन्द्रादयो नृप ध्यातः प्रादुरभूत्तत्र भगवान् विश्वभावनः
ततः सुपर्णाशकृताङ्घ्रिपल्लवः पिशङ्गवासा नवकञ्जलोचनः अदृश्यताष्टायुधबाहुरुल्लसत् श्रीकौस्तुभानर्घ्यकिरीटकुण्डलः तस्मिन् प्रविष्टे सुरकूटकर्मजा मायाविनेशुर्महिना महीयशः स्वप्नो यथा हि प्रतिबोध आगते हरिस्मृतिः सर्वविपद्विमोक्षणम् दृष्ट्वा म्रधे गरुणमावाहमिवारिवाह आवेद्य शूलमहिनो दथकालनेमिः तल्लीलया गरुणमूर्ध्निपतद्गृहीत्वा तेनाहनन्नपसवाहमरिंस्त्रधीशः माली सुमाल्यतिबलौ युधिपेततुर्य चक्रेण कृत्य शिरसावथमाल्यवांस्तम् आहत्य तेङ्मगदया हनदण्डजेन्द्रं तावशिरोच्छिन्नदरेर्नदतो ऋणाद्यः। जय जय स्वस्ति। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे देवासुरसंग्रामे दशमोत्सवः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।